ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चे नरः सदा परमं व्यो महत्तेजा परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां मङ्गलम् दैवतं देवतानां भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्द भगवान् देवकीसुतः अमृतां सोद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य सान्त्यद्देवी नियुज्यते विष्णुं महा विष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यां नमामि पुरुषोत्तमम्